वज्रशायकदहवो जपुष्यति विश्वमानुषगो साह्यामदा समार्यं त्वया युजासहस्कृतेन सहसा सहस्रदा मन्यरिन्द्रो मन्यरे वासुदेवो मन्यरो होता वरुणो जातवेदाः मन्यं विषयेलते मानुशीर्या पाहि नो मन्योदपसा सदोषाः अभीः मन्योपसस्तवीयान्तवसा युजा विजयि शत्रो न अमित्रः रत्रः दस्युः च विश्वावसोऽन्याभरा त्वन्नः त्वमिह मन्योऽभिभूत्योजा स्वयम्भोर्भामो अभिमातिजाहः विष्ठजशनिस्सह वानस्मान् सोऽजप्रदनासु देहि अभागः सन्नपपरेतो अस्मितवक्रत्वाद विशस्य प्रचेतः तन्द्वा मन्यो कृतिर्जहीलाहो स्वातनोद्बलय्या यमेहि अयं ते स्वमेश्यर्वान् प्रतीचीनः सहोरे